श्रुतिस्मृति पुराणानाम् आलयम् करुणालयम् नमामि भगवत्पाद शंकरम् लोकशंकरम्। अपार करुणा सिंधुं ज्ञानदं शांतरूपिणं श्रीचंद्रशेखर गुरुं प्रणमामि मुदान्वहम्। श्री गुरुभ्यो नमः। हरि ओम्। ईर्भिर्वर्धवृषभं चर्षणीनां स्थूरस्य रायो बृहतो य ईशे तमुष्टवाम विदथेष्विन्द्रम् यो वायुना जयति गोमतीषु प्रधृष्णुयानयति वस्यो अच्छा आदेशुष्मा वृषभयेतु पश्चात् उत्तरादधरागा पुरस्तात् आविश्वतो हरिसमेत्वर्वान् इन्द्रद्युम्नगो सुवर्वर्धे ह्यस्मे आदेवो यातु सविता सुरत्नः अन्तरिक्षप्रावहमानो अश्वैः हस्ते दधानो नर्या पुरोणि निवेशयन् च प्रसुवन् च भूम अभिवृतं कृशनैर्विश्वरूपम् हिरण्यशम्यीयजतो बृहन्तम् आस्थाग्रसगो सविता चित्रभानुः कृष्णारजागोऽसितविशीन्दधानः सखानो देवः सविता सवाय आसाविशद्वसुपतिर्वसूनि विश्रयमाना अमतिमुरोचीम् वर्तभोजनमधरासतेन विजनान्त्यावाश्रितिपादो अख्यन् रथको हिरण्यप्रउकम् वहन्तः शश्वद्विषस्य वितर्दैव्यस्य उपस्थे विश्वा भुवनानि तस्थुः विसुपर्णो अन्तरिक्षान्यख्यते गभीरवेपा असुरस्तु नीचः कुवेदानी गोसोर्यः कश्चिकेत प्रथमान्द्यागो रश्मिरस्याततान भगन्धियम् वाजयन्तः पुरुन्धिम् न राशकोऽसोऽग्नास्पतिर्नो अव्यात् आये वामस्य सङ्कथेरगीनाम् प्रिया देवस्य सवितुस्याम आनो विश्वे अस्क्रागमन्तु देवाः मित्रो अर्यमा वरुणः सचोषाः भवने यथा नो विश्वे वृधासः तरन्सुषाः विधुरन्न शवः शन्नो देवा विश्वदेवा भवन्तु शगो सरस्वती सह धीभिरस्तु। ॐ